धन्वने बाहुभ्यामुददे नमः। याद इष शिवतमाशिवं बभोवतेतनुः शिवासरभ्यायातपतया नोरुद्रमणया याते रुद्रशिवातनोरघोरामापकासिने अजानस्तनभाषन्तमया गिरिजन्तामुचाकशैः यामिषं गिरिशन्तहस्तेऽभिवर्षस्तमे शिवाङ्गिरित्रदां कुरु माहि पुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वविज्जगत यक्ष्मगुं सुमना असत् अभ्यवोचदधिभक्ता प्रथमोदैव्योऽभिषक् अहेतुश्च सर्वान् जल्भयन् सर्वाश्च यातु धान्यः असभ्यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमाकुं रुद्रा अमितो दक्षस्यतात्सहस्रशो वैशाकुम्भेण एमहे असभ्यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुत आर्यः उतैनं विश्वा भूतानि ससृष्टो मृडयाननः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोऽध्याम् याश्च ते स्तैषभः पराता भगवो वपा अवदच्च धनुस्त्वं सहस्राक्षशते शुधे शीर्यशल्यानां मुखा सिमोनः सुमनामुप विद्युन्दनकवर्धिनो विशल्यो बाणवागुं उत अनेषण्डशेषव आभुरशङ्गदेः यादेः धर्मेणिष्टमहस्ते भवोपदेदनः तयास्मान् विस्मतस्त्वमयत्वया परिभुजा नमस्ते अस्मायुधायानाददाय दुष्टमे उभाभ्यां तदे नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विस्मतः अधो य उषुतिस्तवारे अस्तं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हर हर महादेव शंभो शंकर। नमो हिरण्यबाहवे नान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शिष्पिञ्जराय त्विषीमदेवधीनां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदामिने क्षेत्राणां पतये नमो नमः सूताय हञ्जायवनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृतायुषधीनां पतये ह्रीं ह्रां ह्रीं ह्रूं जं क्लां क्लीं क्लूं ब्रह्मदेवी समेताय असिताङ्गभैरवाय सर्वशापनिर्वर्तिताय ॐ ह्रीं फट् स्वाहा स्वाहा। ॐ ह्रीं ह्रां ह्रीं ह्रूं जं क्लां क्लीं क्लूं ब्रह्मदेवी समेताय असिताङ्गभैरवाय सर्वशापनिर्वर्तिताय ॐ ह्रीं फट् स्वाहा स्वाहा। ॐ ह्रीं ह्रां ह्रीं ह्रूं जं क्लां क्लीं क्लूं ब्रह्मदेवी समेताय असिताङ्गभैरवाय सर्वशापनिर्वर्तिताय ॐ ह्रीं फट् स्वाहा स्वाहा। ॐ ह्रीं श्रीं क्लीं श्रीं क्लीं श्रीं सर्वराजवशीकरणाय सर्वजनमोहनाय सर्वस्वं शीघ्रं शीघ्रं श्रीं क्लीं श्रीं स्वाहा। ॐ ह्रीं श्रीं क्लीं श्रीं क्लीं श्रीं सर्वराजवशीकरणाय सर्वजनमोहनाय सर्वस्वं शीघ्रं शीघ्रं श्रीं क्लीं श्रीं स्वाहा। ॐ ह्रीं श्रीं क्लीं श्रीं क्लीं श्रीं सर्वराजवशीकरणाय सर्वजनमोहनाय सर्वस्वं शीघ्रं शीघ्रं श्रीं क्लीं श्रीं स्वाहा। ॐ ह्रीं कौमारी समेताय विषविनाशनाय शक्तिधराय नमः स्वाहा। ॐ ह्रीं कौमारी समेताय विषविनाशनाय शक्तिधराय नमः स्वाहा। ॐ ह्रीं कौमारी समेताय विषविनाशनाय शक्तिधराय नमः स्वाहा। ॐ श्रीं ह्रीं श्रीं ह्रीं क्लीं सर्वविघ्ननिवारणाय महाक्रोधभैरवाय नमः स्वाहा। ॐ ह्रीं वाराहि समेताय महा उन्मत्तभैरवाय ह्रीं ॐ स्वाहा। ओम ह्रीं वाराहि समेताय महा उन्मत्तभैरवाय ह्रीं ओम स्वाहा। उन्मत्तभैरवाय नमः। ओम ह्रीं वाराहि समेताय महा उन्मत्तभैरवाय ह्रीं ओम स्वाहा। उन्मत्तभैरवाय नमः। ओम ह्रीं क्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं कपालभैरवाय नमः स्वाहा। कपालभैरवाय नमः। ओम ह्रीं क्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं कपालभैरवाय नमः स्वाहा। कपालभैरवाय नमः। ओम ह्रीं क्रीं ह्रीं क्लीं श्रीं क्लीं श्रीं कपालभैरवाय नमः स्वाहा। कपालभैरवाय नमः। ओम ह्रीं महाभीषणभैरवाय सर्वशापनिवारणाय मम वशं कुरु कुरु स्वाहा। भीषणभैरवाय नमः। ओम ह्रीं महाभीषणभैरवाय सर्वशापनिवारणाय मम वशं कुरु कुरु स्वाहा। भीषणभैरवाय नमः। ओम ह्रीं महाभीषणभैरवाय सर्वशापनिवारणाय मम वशं कुरु कुरु स्वाहा। भीषणभैरवाय नमः। ओम खें खें चण्डी समेताय सर्वशत्रुसंहारणाय संहार भैरवाय नमः स्वाहा। ओम खें खें चण्डी समेताय सर्वशत्रुसंहारणाय संहार भैरवाय नमः स्वाहा। ओम खें खें चण्डी समेताय सर्वशत्रुसंहारणाय संहार भैरवाय नमः स्वाहा। ओम नमः शंभवे नमः भवे नमः शंकराय नमः नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम नमः शंभवे नमः भवे नमः शंकराय नमः शिवाय शिवतराय स्वाहा। महारुद्राय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम ह्रीं गुणगाय अवधारणाय गुरुगुणगाय ह्रीं ओम स्वाहा। कालभैरवाय नमः। ओम नमो भगवते स्वर्णाकर्षण भैरवाय धनधान्यवृद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य गुरु गुरु स्वाहा। स्वर्णाकर्षण कालभैरवाय नमः। ओम नमो भगवते स्वर्णाकर्षण भैरवाय धनधान्यवृद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य गुरु गुरु स्वाहा। स्वर्णाकर्षण कालभैरवाय नमः। ओम नमो भगवते स्वर्णाकर्षण भैरवाय धनधान्यवृद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य गुरु गुरु स्वाहा। स्वर्णाकर्षण कालभैरवाय नमः। ओम ह्रीं ऐं श्रीं नमो भगवते उच्छिष्टजाण्डाले श्री मातङ्गेश्वरी सर्वजनशङ्करे स्वाहा। मातङ्गेश्वरी नमः। ओम ह्रीं ऐं श्रीं नमो भगवते उच्छिष्टजाण्डाले श्री मातङ्गेश्वरी सर्वजनशङ्करे स्वाहा। मातङ्गेश्वरी नमः। ओम ह्रीं ऐं श्रीं नमो भगवते उच्छिष्टजाण्डाले श्री मातङ्गेश्वरी सर्वजनशङ्करे स्वाहा। मातङ्गेश्वरी नमः। ओम ह्रीं ऐं श्रीं नमो भगवते उच्छिष्टजाण्डाले श्री मातङ्गेश्वरी सर्वजनशङ्करे स्वाहा। मातङ्गेश्वरी नमः। ओम ह्रीं श्रीं क्लीं ऐं मानसादेव्यै स्वाहा। मानसादेव्यै नमः। ओम ह्रीं श्रीं क्लीं ऐं मानसादेव्यै स्वाहा। मानसादेव्यै नमः। ओम ह्रीं श्रीं क्लीं ऐं मानसादेव्यै स्वाहा। मानसादेव्यै नमः। नामानि कृत्वा अभिवदयदास्ते। नीराजनं दर्शयामि। नीराजचरणानन्तरं शुद्ध आचमनीयं समर्पयामि। हर नमः पार्वतीपतये हर हर महादेव। शंभो शंकर। पार्वतीपतये हर हर महादेव। शंभो शंकर। पार्वतीपतये हर हर महादेव। हर शंभो शंकर। शंभो शंकर। हर हर महादेव। ब्रह्माकलं ब्रह्महरिः ब्रह्मात्मो ब्रह्मणामृतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमायुतः। अहं वैश्वानरो भूत्वा प्राणिनां देशमाश्रितः प्राणापाय समायुतः प्रजान्यं चतुर्भुजम्। ॐ सहना भवतु सहना भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अन्नदाता सुखी भव, अन्नदाता सुखी भव, अन्नदाता सुखी भव। మనకి పౌర్ణమి రోజు హోమం చేస్తున్నాం. ఈ హోమం చేసినటువంటి సందర్భంలో మనకి ఇక్కడ ఈరోజు శివశక్తి మహాకాళ భైరవ హోమం జరుగుతుంది. ఈ సందర్భంగా మన భక్తుల వితరణతో మన పీఠంలో మనకి ఈరోజు భోజన వితరణ జరిగింది. భక్తులందరికీ కూడా వారు చల్లగా ఉండాలి, ఆశీర్వదింపబడాలి, ఆ భైరవుడు, రాజమాతాంగి దేవి, శివశక్తుల ఆశీర్వాదం ఉండాలని మనందరం కోరుకుంటూ నమో కాళభైరవాయ నమః. నమో కాళభైరవాయ నమః. నమో కాళభైరవాయ నమః. నమో.